गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। कल्यता मम कुरुष्व तावतीं कल्यते भवतु पासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया सुदवदुष्टिमाप्नुयाम्। ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च भाविताः कुर्महे दृढममि सुखासनं पङ्कजाद्यमपि भवत्पराः। तारमन्दरनुचिन्त्य सन्ततं प्राणवायुमपि यम्य निर्मलाः इन्द्रियाणि विषयाददा बहृत् आस्महे भवतु पासनोन्मुखाः। अस्फुटे बभुषिते प्रयत्नतो धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसमन्दरात्रता मुत्वहेम भवतङ्घ्रिसिन्तकाः। विस्फुटावयवभेदसुन्दरं त्वत्प्रभुः सुचिरशीलनावसात् अस्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः। ध्यायतां सकलमूर्तिमीदृशी मुन्मिषन्मधुरता हृदात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देवभासते तस्वमास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरदः परिच्युतौ आरभेमहि सदा रणादिकम्। इत्यमप्पसननिर्भरोल्लस त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां कदाः सञ्चरेम सुगनारदादिवत्। त्वत्समाधिविजये तु यः पुनः मंशुमोषरसिकक्रमेण वा योगवस्यमनिलं षडाश्रयैः उन्नयत् यजषु शूम्नयासनैः। लिङ्गतेऽहमपि सन्त्यचन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्तः सार्थमेव करणे निरीयते। अग्निवासरबलश्च पक्षकैः उत्तरायणजुषा च दैवतैः प्राभितोरविपतं भवत्परो मोदवान् ध्रुवपदान्तमीयते। आस्थितोदमहरालये यथा शेषवक्त्रदहनोष्मनात्यते ईयते भवतु पाश्रयस्तथा वेदसः पदमदः पुरैव वा। तत्र वा तव पते तवावसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुराभिमुच्यते संविभित्य जगदण्डमोजसा। तस्य सक्षिदिभयोमहोनिल द्योमहत्प्रकृतिसप्तकावृतिः तत्तदात्मकदयाभिषन् सुखी यादिते पदमनावृतं विभो। अच्छिरादिकदिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयात् उच्चरन्दमनिलेश पाहि माम्। गोपिका जीवनस्मरणं
ಗೋವಿಂದ ಗೋವಿಂದ ಶ್ರೀಹರಯೇ ನಮಃ.